हरि हरि ज्ञेयं गीता नाम सहस्रं ध्येयं श्रीपति रूप भुजस्रं ज्ञेयं सज्जन संगे चितं ज्ञेयं दीन जनाय च वितं श्रीमद् भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलस्रवथा त्वया निर्विघ्ने नैव कर्तव्यो दासोऽहं तव केशव ओम शांति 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 ब्रह्मये नमः श्री गोपाल कृष्णाय नमः यम प्रपजन्त मनुपेतमपेत कृत्यं त्वयिपायनो विरह कातराजुहाव पुत्रेति तन्मयतया तरवोभिने दुस्तं सर्वभूत हृदयं मणिमानतोऽस्मि नैमिषेषु तमासीनम् अभिवाद्य महामतिं कथामतिरसा स्वादकुशलः शौनको ब्रवीद् शौनको वाच अज्ञानभ्रान्ति विध्वंस कोटि सूर्य समप्रभ सुताख्याहि कथा सारं मम कर्णरसायनं भक्ति ज्ञान विराग्याप्त विवेको वर्धते कथं माया मोह निराशश्च वैष्णवैः क्रियते कथम् इह घोरे कलौ प्राप्ते जीवस्ता सुरतां गतः क्लेशक्लान्तस्य तस्यैव शोधने किं परायणं श्रेयसां यद् भवेत् श्रेयः पावनानां च पावनं कृष्ण प्राप्तिकरं सत्सत्साधनं तर्पदाधुना चिन्तामणिर्लोकसुखं सुरेन्द्र सर्वसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभं श्रुतौ वाच प्रीतिशौनकचित्ते ते यतो पद्मविचार्य च सर्वसिद्धान्तनिष्पन्नं संसारमयन भयनाशनम् भक्तियोगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानप्रयासिनो कालव्यालमुखग्रासत्रासनिर्णाशहेतवे दासनिर्णाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम् एतस्माद्परं किञ्चित् मनः शुद्धेन विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधाकुमं गृहीत्वैव देवास्तत्र समागमन् सुखं नत्वा वदन् सर्वे स्वकार्ये कुशलाः सुधाः कथा सुधां प्रयच्छ स्वगृहीत्वैव सुधामिमाम् एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपाश्यामो वयं सर्वे श्रीमद्भागवतामृतम् क्व सुधा क्व कथा लोके क्व काच क्व मणिर्मान् ब्रह्मधातु विचारेति तदा देवाञ्जहासः अवक्तास्तां विज्ञाय नरदोष कथामृतं श्रीमद्भागवते वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षं तथा भिक्ष पुरा दातापि विस्मितः सच लोके तुलां बद्ध्वा तोलयत् साधना निजः लघुनिन्य निजातानि गौरवेण इदं महत्तदा ऋषिगणः सर्वे विश्वयं परमं येह मेनिरे भगवद्रूपं शास्त्रं भागवतं छितो पठना श्रवणा सद्यो वैकुण्ठ फलदायकम् सप्ताह श्रवणेनैव सर्वथा मुक्तिदायकं शनकादिः पुरा प्रोक्तं नारदाय दयापरैः यद्यपि ब्रह्मसम्बन्धा श्रुतमेतरसुरक्षिणा सप्ताह श्रवणविधिः कुमारैस्तस्य भाषितः शौनको वाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिश्रवे कुतः श्रवण विधिश्रवे कुतः प्रीतिः संयोगः कुतुतैः सह श्रुतौ वाच अत्र ते कृतयिष्यामि भक्तिपुष्टं कथानकं सुखेन मम यत् प्रोक्तं रः शिष्यं विचार्य च एकदा विशालायं चत्वारि ऋषयो मलः सत्सङ्गार्थं समायात ददृशुस्तत्र नारदं कुमारावचो कथं ब्रह्मन्दीनमुखः कुतश्चिन्ताय परो भवान् त्वरितं गमते कुत्र कुतशा गमनं तव इदानीं सुनिश्चित्तोऽसि गतभित्तो यथा जनः तवेदमुक्तसङ्गस्य अनुचितं पदकारणं नारदो वाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु ब्राह्मणं इतस्ततः नापश्यं कुत्रचित् शर्म मनः सन्तोषकारकं करिणा धर्मित्रेण बलिधरेयं बाधिताधुना सत्यं नास्ति तपः शौचं दयाधानं न विद्यते उदरं भरिणो जीवा बराकः कूटभाषणः गर्मन्दः सुमन्दमतयो मन्दभाग्या हि वदृतः पाखण्डनिरतः सन्तो विरक्ताः सपरिग्रहः तरुणी प्रभुता गेः शालको बुद्धिदायकः कन्याया विग्रहो लोभाद्यम्पतीनां च कल्कनम् आश्रमाय एव नैरुद्धास्तीर्थानि चरितस्तथा देवतायतनान्यत्र दुष्टे नष्टानि भूरिशः न योगी न विसिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानले नाद्य साधनं वसुतां गतम् अट्टशूला जनपदः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कलैर्दोषान् पर्यटं न वनीमहं यामनं ततमापन्नो यत्र लीला हरेरभूत् तदाश्रयं मया अदृष्टं श्रूयतां तन्मुनीश्वरः एकाच तरुणी तत्र निशरणा खिन्नमानसा द्वौ वृद्धौ पतितौ पार्श्वे निःसुसन्तापचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदन्ति च तयोः पुरः दश दिक्षु निरीक्षन्ति रक्षितारं निजं वपुः विजमाना सदा श्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूरागतः स्वं कौतुकेन तदन्तिगं मां दृष्ट्वा च्वथिता बाला विहोला चाब्रवीद्वचः
भालो वाचो भो भो साधु क्षण तिष्ठ मचिता विनाशय दर्शन तव लोकस्य सर्वथा घरं परम बहुधा तव वाक्येन दुःख शान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच काशी त्वं का विमोचेमा नार्यः का परमलोचनः वद देवि सविस्तारं स्वस्य दुःखस्य कारणं बालो वाच अहं भक्तिरिति ख्यातात् इमो मे तनयो मतो ज्ञान वैराग्य न मानव कालयोगे न जर्जरो गङ्गाध्यासरितस्ते मम सेवार्थं समागतः तथापि न जने श्रेयः सेवितायाः सुरैरपि इदानीं शृणुमद्भातां सचिन्तस्थं तु बोधन वार्तानि विदितापि तां श्रुत्वा सुखमाभव उत्पन्ना द्रविणे सा वृद्धिं कर्णाटके गता क्वचित् क्वचित् महाराष्ट्रे गुजरे जीर्णतां गता तत्र घोरकलैर्योगात् पाखण्डे हि खण्डिताङ्गका दुर्बलां चिरं याता पुत्राभ्यां समन्दतां वृन्दावनं पुनः प्राप्य नवीनेव सुरूपिणे जाताहं युवती सम्यक् प्रेष्यसे प्रेष्यरूपा तु साम्प्रतम् इमौ तु सहितावत्र श्रुतौ मे क्लिशतः श्रमात् इदं स्थानं परित्यज्य विदेशं गमिते मया दृढत्वं समायातौ तेन दुःखेन दुःखिता सां तु तरुणी कस्मान् श्रुतौ उद्वृद्धाभिमौ कुतः त्रयाणां सहचारित्वात् वैपरीत्यं कुतः स्थितं घटभुक्ते जरठा माता तरुणोतनया विजे अतः शोचामि चात्मानं विस्मयाभिष्टमानसा बलयोगनिधे धीमन् कारणं चात्र किं भवेद् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वेतत्त्वानघे न विषादस्त्वया कार्यो हरिष्यन्ते करिष्यति सुत उवाच क्षणमात्रेण तत् ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणु स्वाभहिता बाले युगोऽयं दारुणकले तेन लुप्तः सदाचार योगमार्गस्तपांसि च जनाः सुरायन्ते साधि दुष्कर्मकारिणः यः सन्तो पिशीदन्ति प्ररिष्यन्ति ह्य साधव धत्ते धैर्यं तु यो धीमान् शरीरः पणितो धवा अस्पृश्य अस्पृश्यानवलोकेयं शेषभारकरी धरा वर्षे वर्षे क्रमः जाता मङ्गल दृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षिता नुरागान्धर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्तु तरुणेन वा धन्यं वृन्दावनं तेन भक्तिर्नृत्यति अत्र च अत्रेमो ग्राहका भावान्नजरामपि मुञ्चतः किञ्चिदात्मसुखेन यः प्रसुप्तिर्मन्यते नयः श्रीभक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो हिषुचिः कलौ प्रवृत्ते तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणाप्यधर्मः कथमीक्षते इमं मे संशयं चिन्तयित्वाच सुखिता स्वयं नारद उवाच यदि पृष्ठस्थया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि देवते प्रश्नन्ति गमिष्यति यदा मुकुन्दो भगवान् स्मान् त्यक्त्वा स्वपदं गतः तद्दिनाश कलिरायातः सर्वसाधनदायकविजये राज्ञाधीरवचरणं गतः न मया मारणीयोऽयं सारङ्ग इव साधव यथलं नास्ति तपसा न योगेन समाधिना तथलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं करिं दृष्ट्वा सारवत् शारदीरसं कृष्णदातः स्थापितवान् कल्याणं सुखाय च कुकर्माचरणा पदार्था संस्था रूमो विजयी मास्तु सायता विजयभागवती माता गृहे गृहे जने जने कायकाकं सारस्तः अतीव भूमिकर्मा नास्तिका वरवादनः ते तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कां कुरु महालोम कृष्णाङ्गे कुलचेतसा तेऽपि तिष्ठन्ति तपसि तपसारस्ततो गतः मनुषस्ता जया लोकात्मपाठं ब्रह्मापाठण्डसंशयास्त्रास्त्रान् शास्त्रान् व्यसना चैव ध्यानयोगफलं गतं पणितास्तु कलचेण रमन्ति महिषा इव पुत्रस्योत्पादने दक्षा विसाधने नयि वैष्णवता कुत्रसम्प्रदाय पुराशरा एवं प्रलयतां प्राचो वस्तुसार स्थले स्थले अयं तु युवधर्मो हि वर्तते कशदूषणम् अतस्तु पुनरेकाक्षसाधे निकटे स्थितः श्रुतो वाचन इति तद्वचनं श्रुत्वापि स्वयं परमं गता भक्तिरुचे वचो भूय श्रूयतां तत्सामनग श्रीभक्ति उवाच सुरक्षे त्वं च धन्यसि मध्वाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति जयति जयति मायां यस्य कायाधवस्ते जयति जयति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि इति श्रीपदपुराणे उत्तरखण्डे श्रीमद्भागवतमहात्म्ये भक्तिनाथसमागमना प्रथमोदय श्रीहरये नमः भक्तिश्रुतवतौ तरुणौ गृहीता प्रेमैकरूपा सहसा विराजे श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुरु वदन्ति गोविंद गोविंद हरे मुरारी गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणे गोविंद दामोदर महाधवेति भक्ति सुतौत तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विराजित श्रीकृष्ण गोविंद हरे मुरारे नाथेति नामानि मुहुरु वदन्ति।
Govinda Govinda Hare Murare Govinda Govinda Mukunda Krishna Govinda Govinda Ratanga Pani Govinda Damo Dharma Daveti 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 Hari Hari Jai Sriman Narayana Narayana Sriman Narayana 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 Sriman Narayana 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 Goriya Sri Vrindavan Bihari Lal Ki Jai Sridhar Swami Maharaj Ki